श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इदं शरीरं कौन्तेय। इदं शरीरं कौन्तेय। क्षेत्रमित्यभिधीयते। क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः। एतद्यो वेत्ति तं प्राहुः। क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञ इति तद्विदः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि। क्षेत्रज्ञं चापि मां विद्धि। सर्वक्षेत्रेषु भारत। सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानम्। क्षेत्रक्षेत्रज्ञयोर्ज्ञानम्। यत्तज्ज्ञानं मतं मम। यत्तज्ज्ञानं मतं मम। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् च। तत्क्षेत्रं यच्च यादृक् च। यद्विकारि यतश्च यत्। यद्विकारि यतश्च यत्। स च यो यत्प्रभावश्च। स च यो यत्प्रभावश्च। तत्समासेन मे शृणु। तत्समासेन मे शृणु। तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत्। तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत्। स च यो यत्प्रभावश्च तत्समासेन मे शृणु। स च यो यत्प्रभावश्च तत्समासेन मे शृणु। तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत्। स च यो यत्प्रभावश्च तत्समासेन मे शृणु। तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत्। स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतम्। ऋषिभिर्बहुधा गीतम्। छन्दोभिर्विविधैः पृथक्। छन्दोभिर्विविधैः पृथक्। ब्रह्मसूत्रपदैश्चैव। ब्रह्मसूत्रपदैश्चैव। हेतुमद्भिर्विनिश्चितैः। हेतुमद्भिर्विनिश्चितैः। ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक्। ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक्। ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक्। ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक्। ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो। महाभूतान्यहङ्कारो। बुद्धिरव्यक्तमेव च। बुद्धिरव्यक्तमेव च। इन्द्रियाणि दशैकञ्च। इन्द्रियाणि दशैकञ्च। पञ्चचेन्द्रियगोचराः। पञ्चचेन्द्रियगोचराः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च। इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च। इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च। इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः दुःखम्। इच्छा द्वेषसुखं दुःखम्। सङ्घातश्चेतना धृतिः। सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन। एतत् क्षेत्रं समासेन। सविकारमुदाहृतम्। सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं रिपीट्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम्। अमानित्वमदम्भित्वम्। अहिंसा क्षान्तिरार्जवम्। अहिंसा क्षान्तिरार्जवम्। आचार्योपासनं शौचम्। आचार्योपासनं शौचम्। स्थैर्यमात्मविनिग्रहः। स्थैर्यमात्मविनिग्रहः। अमानित्वमदम्भित्वमहिंसा क्षान्तिरार्जवम्। अमानित्वमदम्भित्वमहिंसा क्षान्तिरार्जवम्। आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। आचार्योपासनम् शौचम् स्थैर्यमात्मविनिग्रहः। अमानित्वमदम्भित्वमहिंसा क्षान्तिरार्जवम्। आचार्योपासनम् शौचम् स्थैर्यमात्मविनिग्रहः। अमानित्वमदम्भित्वमहिंसा क्षान्तिरार्जवम्। आचार्योपासनम् शौचम् स्थैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम्। इन्द्रियार्थेषु वैराग्यम्। अनहङ्कार एव च। अनहङ्कार एव च। जन्म मृत्युजरा व्याधि। जन्म मृत्युजरा व्याधि। दुःखदोषानुदर्शनम्। दुःखदोषानुदर्शनम्। इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च। इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च। जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च। जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च। जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। असक्तिरनभिष्वङ्गः। असक्तिरनभिष्वङ्गः। पुत्रदारगृहादिषु। पुत्रदारगृहादिषु। नित्यं च समचित्तत्वम्। नित्यं च समचित्तत्वम्। इष्टानिष्टोपपत्तिषु। इष्टानिष्टोपपत्तिषु। असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु। असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु। नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु। नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु। असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु। नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु। असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु। नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन। मयि चानन्ययोगेन। भक्तिरव्यभिचारिणी। भक्तिरव्यभिचारिणी। विविक्तदेशसेवित्वम्। विविक्तदेशसेवित्वम्। अरतिर्जनसंसदि। अरतिर्जनसंसदि। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी। विविक्तदेशसेवित्वमरतिर्जनसंसदि। विविक्तदेशसेवित्वमरतिर्जनसंसदि। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी। विविक्तदेशसेवित्वमरतिर्जनसंसदि। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी। विविक्तदेशसेवित्वमरतिर्जनसंसदि। अध्यात्मज्ञाननित्यत्वम्। अध्यात्मज्ञाननित्यत्वम्। तत्त्वज्ञानार्थदर्शनम्। तत्त्वज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्तम्। एतज्ज्ञानमिति प्रोक्तम्। अज्ञानं यदतोऽन्यथा। अज्ञानं यदतोऽन्यथा। अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम्। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्तमज्ञानैर्यदतोऽन्यथा। एतज्ज्ञानमिति प्रोक्तमज्ञानैर्यदतोऽन्यथा। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्तमज्ञानैर्यदतोऽन्यथा। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्तमज्ञानैर्यदतोऽन्यथा। ज्ञेयं यत्तत् प्रवक्ष्यामि। ज्ञेयं यत्तत् प्रवक्ष्यामि। यज्ञात्वामृतमश्नुते। यज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म। अनादिमत्परं ब्रह्म। न सत्तन्नासदुच्यते। न सत्तन्नासदुच्यते। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। सर्वतः पाणिपादं तत्। सर्वतः पाणिपादं तत्। सर्वतोक्षिशिरोमुखम्। सर्वतोक्षिशिरोमुखम्। सर्वतः श्रुतिमल्लोके। सर्वतः श्रुतिमल्लोके। सर्वमावृत्य तिष्ठति। सर्वमावृत्य तिष्ठति। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम्। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम्। सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम्। सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम्। सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासम्। सर्वेन्द्रियगुणाभासम्। सर्वेन्द्रियविवर्जितम्। सर्वेन्द्रियविवर्जितम्। असक्तं सर्वभृच्छैव। असक्तं सर्वभृच्छैव। निर्गुणं गुणभोक्तृ च। निर्गुणं गुणभोक्तृ च। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्। असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च। असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्। असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्। असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानाम्। बहिरन्तश्च भूतानाम् अचरं चरमेव च अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिके च तत् दूरस्थं चान्तिके च तत् बहिरन्तश्च भूतानामचरं चरमेव च बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिके च तत् सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिके च तत् बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिके च तत् बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु अविभक्तं च भूतेषु विभक्तमिव च स्थितम् विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च ग्रसिष्णुप्रभविष्णु च अविभक्तं च भूतेषु विभक्तमिव च स्थितम् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यम् ज्ञानं ज्ञेयं ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानम् इति क्षेत्रं तथा ज्ञानम् ज्ञेयं चोक्तं समासतः ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः। मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः। मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनाधि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानाम् भोक्तृत्वे हेतुरुच्यते। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः। परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः। परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः। परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः। परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। य एवं वेत्ति पुरुषम्। य एवं वेत्ति पुरुषम्। प्रकृतिं च गुणैः सह। प्रकृतिं च गुणैः सह। सर्वथा वर्तमानोऽपि। सर्वथा वर्तमानोऽपि। न स भूयोऽभिजायते। न स भूयोऽभिजायते। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह। सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह। सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह। सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। अन्ये त्वेवमजानन्तः। अन्ये त्वेवमजायन्तः। श्रुत्वान्येभ्यः उपासते। श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव। तेऽपि चातिरन्त्येव। मृत्युं श्रुतिपरायणाः। मृत्युं श्रुतिपरायणाः। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं। मृत्युम् श्रुतिपरायणाः। अन्ये त्वेवमजानन्तम् श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युम् श्रुतिपरायणाः। यावत् सञ्जायते किञ्चित्। यावत् सञ्जायते किञ्चित्। सत्त्वं स्थावरजङ्गमम्। सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात्। क्षेत्रक्षेत्रज्ञसंयोगात्। तद्विद्धि भरतर्षभ। तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। समं सर्वेषु भूतेषु। समं सर्वेषु भूतेषु। तिष्ठन्तं परमेश्वरम्। तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तम्। विनश्यत्स्व विनश्यन्तम्। यः पश्यति स पश्यति। यः पश्यति स पश्यति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। विनश्यत्स्व विनश्यन्तं यः पश्यन्ति स पश्यति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तं यः पश्यन्ति स पश्यति। समं पश्यन् हि सर्वत्र। समं पश्यन् हि सर्वत्र। समवस्थितमीश्वरम्। समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानम्। न हि नस्त्यात्मनात्मानम्। ततो याति परां गतिम्। ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम्। न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। प्रकृत्यैव च कर्माणि। प्रकृत्यैव च कर्माणि। क्रियमाणानि सर्वशः। क्रियमाणानि सर्वशः। यः पश्यति तथात्मानम्। यः पश्यति तथात्मानम्। अकर्तारं स पश्यति। अकर्तारं स पश्यति। प्रकृत्यैव च कर्माणि। क्रियमाणानि सर्वशः। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। यः पश्यति तथात्मानमकर्तारं स पश्यति। यः पश्यति तदात्मानमकर्तारं स पश्यति। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। यः पश्यति तथात्मानमकर्तारं स पश्यति। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः। यः पश्यति तदात्मानमकर्तारं स पश्यति। यदा भूतपृथग्भावम् यदा भूतपृथग्भावम् एकस्थमनुपश्यति एकस्थमनुपश्यति। तत एव च विस्तारम् तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा। ब्रह्म सम्पद्यते तदा। यदा भूतपृथग्भावमेकस्थमनुपश्यति यदा भूतपृथग्भावमेकस्थमनुपश्यति। तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा। तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा। यदा भूतपृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा। यदा भूतपृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा। अनादित्वान् निर्गुणत्वात् अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते न करोति न लिप्यते। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सौक्ष्म्यात् यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते आकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते तथात्मानोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा प्रकाशयत्येकः यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नम् क्षेत्रं क्षेत्री तथा कृत्स्नम् प्रकाशयति भारत प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रजयोरेवम् क्षेत्रक्षेत्रजयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः।